भो परमात्मन्नधोक्षज। हृषीकेश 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 नमोऽस्तु ते। नृसिंहानन्त गोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यातं समयासु जनार्दन। यन्मया चिन्तितं दृष्टं स्वचिन्तवशवर्तिना। आकर्णय महाबाहो तच्छमं नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्धात्त पापं शमय मे अच्युत। यच्चापराह्नी सायाह्ने मध्याह्ने च तथा निशि। कायेन मनसा वाचा कृतं पापमजानता जानता च हृषीकेश पुण्डरीकाक्षमाधव। नामत्रयोच्चारणतः सर्वं यातु मम क्षयं। शरीरं मे हृषीकेश पुण्डरीकाक्षमाधव। नामत्रयोच्चारणतः सर्व यातु मम क्षयं। शरीरं मे हृषीकेश पुण्डरीकाक्षमानसं। पापं प्रशममायातु वाक्कृतं मम माधव। यद्भुञ्जानपिबंस्तिन् त्रपज्ञाग्रत् यदा स्थितः।